नमस्सर्वेभ्यः सुस्सायं च। अद्य संस्कृतसाहित्य इतिहासे संस्कृत अलङ्कारशास्त्रग्रन्थानाम् इतिहासं पठामः। तत्र आदौ श्रीभरतमुनेः नाट्यशास्त्रं क्रिस्तोः पूर्वं द्वितीयशताब्द्याम् अस्ति। तस्य रससम्प्रदायस्य ग्रन्थः वर्तते। ग्रन्थे अस्मिन् 37 वा अध्यायाः सन्ति। 5,000 पद्यानि गद्यानि च वर्तन्ते। क्रिस्तोः पश्चात् 6th शतके श्रीभामहस्य काव्यालङ्कारः अलङ्कारसम्प्रदाये। ग्रन्थेऽस्मिन् 6 परिच्छेदाः वर्तन्ते। तत्र 400 पद्यानि सन्ति। अस्मिन् ग्रन्थे भामहालङ्कारे 40 अलङ्कारान् वर्णयति अयं ग्रन्थः। 60,100 पद्येषु 40 अलङ्काराणां व्याख्या वर्णनं वर्तते। तत्र 6th-7th शतके एव श्रीदण्डिनः काव्यादर्शः इति ग्रन्थः अभवत्। तत्र गुणसम्प्रदायस्य ग्रन्थः अस्ति। ग्रन्थेऽस्मिन् परिच्छेदत्रयं वर्तते। 60,600 पद्यानि सन्ति अस्मिन् ग्रन्थे। तत्र 8th-9th शतके श्रीवामनस्य काव्यालङ्कारसूत्रम् इति ग्रन्थः अभवत्। ग्रन्थे अस्मिन् रीतिसम्प्रदायं वर्णयति। अस्मिन् ग्रन्थे 5 अधिकरणानि वर्तन्ते। 20,300 सूत्राणि सन्ति काव्यालङ्कारसूत्रे। 8th-9th शतके एव श्री उद्भटस्य काव्यालङ्कारसारसङ्ग्रहः नाम ग्रन्थः अभवत्। अयं ग्रन्थः अपि अलङ्कारसम्प्रदायस्य वर्तते। अस्मिन् ग्रन्थे 41 अलङ्कारान् वर्णयति। तत्र ग्रन्थेऽस्मिन् 6 वर्गाः ऊन अशीतिः उत 970 कारिकाश्च सन्ति। 9th शतके श्री रुद्रदस्य काव्यालङ्कारः अपि अलङ्कारसम्प्रदायस्य वर्तते। ग्रन्थेऽस्मिन् 17 अध्यायाः सन्ति। 34,700 पद्यानि आर्याछन्दसि दत्तं वर्तते। श्री आनन्दवर्धनाचार्यस्य ध्वन्यालोकः ध्वनिसम्प्रदायस्य वर्तते। आनन्दवर्धनाचार्यस्य कालः 55,800 शतकादारभ्य 84,800 वर्षपर्यन्तमस्ति। ध्वन्यालोके
चत्वारः उद्योताः 17,100 वर्तन्ते। दशमशतके श्री अभिनवगुप्तस्य भाष्य द्वयं वर्तते। नाट्यशास्त्रस्य अभिनवभारती, ध्वन्यालोकस्य लोचनम् इति व्याख्याद्वयं लिखितवान् अभिनवगुप्ताचार्यः। सः रससम्प्रदायस्य वक्ता वर्तते। एवं श्रीकुन्दकः 11 शतके वक्रोक्तिजीवितं लिखितवान्। सः वक्रोक्तिसम्प्रदायस्य वक्ता अस्ति। वक्रोक्तिजीवितं नाम ग्रन्थे 4 उन्मेषाः सन्ति। तत्र अध्यायः उन्मेष इति नाम्नि वर्तते। 11 शतके एव श्रीमहिमभट्टः व्यक्तिविवेकः नाम ग्रन्थं लिखितवान्। सः अनुमानसम्प्रदायस्य वर्तते। व्यक्तिविवेके विमर्शत्रयं वर्तते। अत्र 3 अध्यायाः सन्ति। अध्यायस्य नाम विमर्शः इति अस्ति। 11तमशतके एव श्रीभोजराजः अलङ्कारसम्प्रदाये सरस्वतीकण्ठाभरणम् इति ग्रन्थं रससम्प्रदाये शृङ्गारप्रकाशः इति ग्रन्थं च लिखितवान्। तत्र सरस्वतीकण्ठाभरणे 5 परिच्छेदाः वर्तन्ते। तत्र रस, भाव, नायकनायिका भेद, सन्धि, भारती आदि वृत्तीनां च परिचयः वर्तते। शृङ्गारप्रकाशे 36 अध्यायाः सन्ति। तत्र शब्दः, अर्थः, साहित्यं, रूपकं, रति, शृङ्गारः चेति विषयाणां प्रतिपादनं वर्तते। 11तमशतके श्रीमम्मटभट्टस्य काव्यप्रकाशः नाम ग्रन्थः ध्वनिसम्प्रदाये वर्तते। काव्यप्रकाशे 10 उल्लासाः सन्ति। काव्यप्रकाशे अध्यायस्य नाम उल्लासः इत्यस्ति। 11तमशतके एव श्रीक्षेमेन्द्रः औचित्यविचारचर्चां नाम ग्रन्थं लिखितवान्। औचित्यसम्प्रदायस्य वर्तते। ग्रन्थमिदं गद्यपद्यमयी अस्ति। ग्रन्थोऽयं गद्यपद्यमयी अस्ति। श्रीरुय्यकः 12तमशतके अलङ्कारसर्वस्वं नाम ग्रन्थं लिखितवान्। अयं ग्रन्थः अपि अलङ्कारसम्प्रदायस्य वर्तते। श्रीहेमचन्द्राचार्यः 11तमशतके काव्यानुशासनं नाम ग्रन्थं लिखितवान्। अयं ग्रन्थः अलङ्कारसम्प्रदायस्य वर्तते। तत्र 8 अध्यायाः सन्ति काव्यानुशासने। 14 शतके श्रीविश्वनाथः साहित्यदर्पणं लिखितवान्। साहित्यदर्पणः रससम्प्रदाये वर्तते। साहित्यदर्पणे 10 परिच्छेदाः सन्ति। तत्र ग्रन्थस्य नाम, अध्यायस्य नाम परिच्छेदः इत्यस्ति। तत्र काव्यप्रयोजनं, काव्यलक्षणम्, अभिधा, लक्षणा, व्यञ्जना, रसाः, भावाः, ध्वनिकाव्यं, गुणीभूतव्यङ्ग्यकाव्यं, व्यञ्जनव्यापारं, रूपकं, काव्यदोषाः, गुणत्रयं, रीतिचतुष्टयं, शब्दालङ्कारः, अर्थालङ्कारश्च प्रतिपाद्यते। कुत्र? विश्वनाथस्य साहित्यदर्पणे। 13 शतके विद्यानाथस्य प्रतापरुद्रयशोभूषणं नाम ग्रन्थः अभवत्। ग्रन्थं
अयं ग्रन्थः अपि सम्पूर्ण अलङ्कारशास्त्रः एव ग्रन्थे अस्मिन् प्रतिपाद्यते। तत्र प्रतापरुद्रेशोभूषणे 9 प्रकरणानि सन्ति। तत्र प्रथमप्रकरणे नायकस्य वर्णनं वर्तते, तृतीयप्रकरणे नाटकस्य वर्णनं वर्तते, चतुर्थप्रकरणे रसस्य प्रतिपादनमपि वर्तते। 17 शतके श्रीजगन्नाथपण्डितः रसगङ्गाधरः नाम ग्रन्थे रससम्प्रदायस्य प्रतिपादनं क्रियते। रसगङ्गाधरे आननद्वयं वर्तते। तत्र अध्यायस्य नाम आननम् इत्यस्ति। 10शतके श्रीराजशेखरः काव्यमीमांसा नाम ग्रन्थं लिखितवान्। अयं ग्रन्थः अपि सम्पूर्ण अलङ्कारशास्त्रसम्बद्धः वर्तते। तत्र काव्यमीमांसायाम् 18 अधिकरणानि सन्ति। तत्र कविरहस्यं नाम प्रथम अधिकरणे पुनः 18 अध्यायाः वर्तन्ते। काव्यमीमांसायाः प्रथम अधिकरणमेव एतावत्पर्यन्तं लभ्यते अस्माकं पुरतः। अन्ये सन्ति वा न सन्ति वा इत्यपि कोऽपि न जानाति। इतोपि बहवः अलङ्कारशास्त्रग्रन्थाः सन्ति। केषाञ्चित् नामानि वदामि। श्रीधरस्य काव्यप्रकाशविवेकः, भट्टदौदस्य काव्यकौतुक, जगन्नाथपण्डितस्य रसगङ्गाधरः, रामचन्द्रगुणचन्द्रयोः नाट्यदर्पणं, नन्दिकेश्वरस्य अभिनयदर्पणं, विश्वनाथकविराजस्य साहित्यदर्पणं, विद्यानाथस्य प्रतापरुद्रेशोभूषणं, कार्तिकतिरुनाൾ बालरामवर्म महाराजस्य बालरामभारत, रुद्रडस्य काव्यालङ्कारसारसङ्ग्रहः, बिल्हणस्य विक्रमाङ्गदेवचरितं, राजशेखरस्य काव्यमीमांसा, भोजराजस्य शृङ्गारप्रकाश, सरस्वतीकण्ठाभरणं, क्षेमेन्द्रस्य औचित्यविचारचर्चा, रुय्यगस्य अर्थात् राजानगरुय्यगस्य अलङ्कारसर्वस्वसूत्रवृत्तिः, जयदेवस्य चन्द्रालोकः, अप्पय्यदीक्षितस्य कुवलयानन्दः, अप्पय्यदीक्षितस्यैव चित्रमीमांसा, कुन्दकस्य वक्रोक्तिजीवितं, महिमभट्टस्य व्यक्तिविवेकं, भट्टनायकस्य हृदयदर्पणम्, उद्भटस्य काव्यालङ्कारसारसङ्ग्रहः उत उद्भटालङ्कारः इति नाम्नि अपि प्रसिद्धः वर्तते। लोल्लडस्य नाट्यशास्त्रटीका, मुकुलस्य अभिधावृत्ति मातृका नाम ग्रन्थः वर्तते। रुद्रडस्य शृङ्गारतिलकं, नमिसाधोः रुद्रडालङ्कारटीका, क्षीरस्वामिनः अभिनवराघव, अजितसेनस्य अलङ्कारचूडामणि, अजितसेनस्यैव शृङ्गारमञ्जरी, माणिक्यचन्द्रस्य सङ्केतः नाम काव्यप्रकाशटीका, हेमचन्द्रस्य काव्यानुशासनं, जयमङ्गलस्य कविशिक्षा, नागवर्मणः काव्यालोचना, वाग्भटस्य वाग्भटालङ्कार, देवेश्वरस्य कविकल्पलता, वाग्भटद्वितीयस्य काव्यानुशासना,
मलयजपण्डितस्य साहित्यसार राजराजस्य राजराज्यम् आशाधरस्य त्रिषष्टिस्मृतिशास्त्र धर्मदासस्य विदग्धमुखमण्डनं शारदातनयस्य भावप्रकाशनं विश्वनाथद्वितीयस्य साहित्यसुधासिन्धुः चेति साहित्यग्रन्थाः बहवः सन्ति। एवं संस्कृतसाहित्य इतिहासः समाप्तः। इतोपि ग्रन्थाः सन्ति, स्वयमेव अन्विष्य अध्ययनं कुर्वन्तु। धन्यवादः।